श्री लक्ष्मी नारायण कवचम्। श्री भैरवुवाच अधुना देवी वक्ष्यामि लक्ष्मी नारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया। श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवः प्रसीदति परः पुमान्। यस्य धारणमात्रेण ब्रह्मा लोकपितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः। सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः वायुश्च लोके वरुणो यादसां पतिः। कुबेरो विधनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरस्यति दानवान्। जघान रावणादेश किं वक्ष्येऽहमतः परम् कवचस्यास्य सुभगे कथितो यं मुनिः शिवः। त्रिष्टुप्छन्दो देवता च लक्ष्मी नारायणो मतः रमा बीजं पराशक्तिस्तारं कीलकमेश्वरी भोगापवर्ग सिद्ध्यर्थं विनियोग इति स्मृतः। ओम अस्य श्री लक्ष्मी नारायण कवचस्य शिव ऋषिः त्रिष्टुप छन्दः श्री लक्ष्मी नारायण देवता श्रीं बीजं ह्रीं शक्तिः ओम कीलकम् भोगापवर्ग सिद्ध्यर्थे पाठे विनियोगः। पूर्णेन्दुवदनं पीतावसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मी नारायणं भजे। ओं वासुदेवोऽवतु मे मस्तकं सशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मी विष्णु समन्ततः। हसो नेत्रेवता लक्ष्मी गोविंदो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः। श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मी कंठं सदा पातु देवो लक्ष्मी जनार्दनः। नारायणाय बाहुमे पातु लक्ष्मी गदाग्रजः नमः पार्श्वौ सदा पातु लक्ष्मी नंदैकनंदनः। आं आं इं इं पादुवक्षो ओम लक्ष्मी त्रिपुरेश्वरः। ओम ओम ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः। ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं हसो लक्ष्मी नृसिंहकः। ओम औं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः। कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः। चं छं झं झं पातु शिष्णं लक्ष्मी लक्ष्मीश्वरः प्रभुः। टं ठं डं ढं कटिं पातु नारायणाय नायकः। तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः। पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं ब्रं ब्लं वं पातु जङ्घे हसौ लक्ष्मी गदाधरः। शं शं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत्। लङ्क्षः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात्। ङ्लं ञं ङ्लं नं मं मे पातु लक्ष्मी सह सकलं वपुः। इन्द्रो मां पूर्वतः पातु वह्निर्वह्नो सदावतु। यमो मां दक्षिणे पातु नैऋत्यां निर्दिश्य मां। वरुणः पश्चिमे व्यान्मां वायव्येवतु मामरुत्। उत्तरे धनदः पायात् ईशान्यामीशरोवतु। वज्रशक्ति दण्डखड्गा पाशयष्टि ध्वजाङ्किताः। सशूलाः सर्वदा पान्तु दिगीशा परमार्थदा। अनन्तः पात्वद्धो नित्यमूर्धे ब्रह्मावतास्य मां। दश दिक्षु सदा पातु लक्ष्मी नारायणः प्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरो वतात् सायं निषादो नरसिंहका
संकर्षणो अर्धरात्रे व्यात् प्रभाते व्यात् त्रिविक्रमः अनिरुद्धः सर्वकालं विश्वक्षेणस्य सर्वतः रणे राजकुले द्यूते विवादे शत्रुसंकटे ओम ह्रीं ह्रसौ ह्रीं श्रीं मूलं लक्ष्मी नारायणो वतु ओम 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 रणराजचौरिरिपुतः पायास्य मां केशवः ह्रीं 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 हः हसौ हस हसौ वहनेर्वतान माधवः ह्रीं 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 जलपर्वताग्निभयतः पायात्नन्तो विभुः श्रीं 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 सससाललं प्रतिदिनं लक्ष्मीधवः पातु माम् इतीदं कवचं दिव्यं वज्रपञ्जरकाविधं लक्ष्मीनारायणश्रेष्ठं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मी संवननं तत्त्वं परमार्थरसायनं मंत्रगर्भं जगत्सारं रहस्यं त्रिदिवौकशां दशवारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्येत् लक्ष्मीनारायणं सुधिः त्रिसन्ध्यं यः पठे नित्यं कवचन्मन्मुखोद्दितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचेनपदस्तोपे यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेत् मोक्षं ससाधकः गन्धाष्टकेन विलिख्येद्रौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट सौवर्णेनाथ वेष्टयेत् धारयेद् गुटिकां मूर्धने लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्याशु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सा बन्धीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः गुरुपदेशतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्षपुरश्चर्या फलमवाप्नोति साधकः बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन नः सिद्धिः स्यान्मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमम् गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं सुयोनिवत् अधुना देवी वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवः प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मा लोकपितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः वायुश्च लोके वरुणो यादसां पतिः कुबेरो विधनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरस्यति दानवान् जघान् रावणादेश्य किं वक्ष्येऽहमतः परम् कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः त्रिष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः रमा बीजं पराशक्तिस्तारं कीलकमेश्वरी भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः ॐ अस्य श्री लक्ष्मीनारायणकवचस्य शिवऋषिः त्रिष्टुप्छन्दः श्रीलक्ष्मीनारायणदेवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः
पूर्णेन्दुवदनं पीतावसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहां ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुसमन्ततः। हसौ नेत्रे वता लक्ष्मी गोविन्दो जगतां पतिः। ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः। श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः। लक्ष्मी कंठं सदा पातु देवो लक्ष्मी जनार्दनः। नारायणाय बाहुमे पातु लक्ष्मी गदाग्रजः। नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः। आं आं इं इं पादुवक्षो ॐ लक्ष्मी त्रिपुरेश्वरः। ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः। ह्रीं ह्रीं ऐं ऐं पातु पृष्ठां हसौ लक्ष्मी नृसिंहकः। ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः। कां खां गां घां गुदं पातु श्रीं लक्ष्मी कैटभान्तकः। चां चां जां झां पातु शिश्नां लक्ष्मी लक्ष्मीश्वरः प्रभुः। टां ठां डां ढां कटिं पातु नारायणाय नायकः। तां तां दां धां पातु चोरु नमो लक्ष्मी जगत्पतिः। पां फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं ब्रां ब्लां वां पातु जङ्घे हसौ लक्ष्मी गदाधरः। शं शं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत्। लङ्क्षः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात्। ङ्लं ञं ङ्लं नं मं मे पातु लक्ष्मी सह सकलं वपुः। इन्द्रो मां पूर्वतः पातु वह्निर्वह्नो सदावतु। यमो मां दक्षिणे पातु नैऋत्यां निर्तिश्यवाम्। वरुणः पश्चिमे व्यान्मां वायव्येवतु मामरुत्। उत्तरे धनदः पायात् ईशान्यामी शरोवतु। वज्रशक्ति दंड खड्गा पाशयष्टि ध्वजाङ्किताः। सशूलाः सर्वदा पान्तु दिगीशा परमार्थदा। अनन्तः पात्वद्धो नित्यमूर्धे ब्रह्मावतास्य माम्। दश दिक्षु सदा पातु लक्ष्मी नारायणः प्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरो वतात् सायं निषादो नरसिंहका। संकर्षणो अर्धरात्रे व्यात् प्रभाते व्यात् त्रिविक्रमः। अनिरुद्धः सर्वकालं विश्वक्षेणस्य सर्वतः। रणे राजकुले द्यूते विवादे शत्रुसङ्कटे। ॐ ह्रीं ह्रसौ ह्रीं श्रीं मूलं लक्ष्मी नारायणो वतु। ॐ ॐ ॐ रणराजचौरिरिपुतः पायास्य मां केशवः। ह्रीं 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 हः हः हसौ हस हसौ वह्निर्वतान् माधवः। ह्रीं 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 जलपर्वताग्निभयतः पायात्नन्तो विभुः। श्रीं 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 सससाललं प्रतिदिनं लक्ष्मीधवः पातु माम्। इतीदं कवचं दिव्यं वज्रपञ्जरकाविधं। लक्ष्मीनारायणश्रेष्ठं चतुर्वर्गफलप्रदं। सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं। लक्ष्मी संवननं तत्त्वं परमार्थरसायनं। मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवोकशां। दशवारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः। स्वप्ने वरप्रदं पश्येत् लक्ष्मी नारायणं सुधिः। त्रिसन्ध्यं यः पठे नित्यं कवचन्मन्मुखोद्दितं। स याति परमं धाम वैष्णवं वैष्णवेश्वरः। महाचेनपदस्तोपे यः पठेदात्मचिन्तकः। आनन्दपूरितस्तूर्णं लभेत् मोक्षं ससाधकः। गन्धाष्टकेन विलिखिद्रौ भूर्जे जपन्मनुं। पीतसूत्रेण संवेष्ट सौवर्णेनाथ वेष्टयेत्।
धारयेद् गुटिकां मूर्धने लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्याशु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सा बन्धीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः गुरुपदे सतो धृत्वा गुरुं ध्यात्वा मनुञ्जपन् वर्णलक्षपुरश्चर्या फलमवाप्नोति साधकः बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेनः सिद्धिः स्यान्मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वात्तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं सुयोनिवत् अधुना देवी वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवः प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मा लोकपितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः वायुश्चबलवान् लोके वरुणो यादसां पतिः कुबेरो विधनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरस्यति दानवान् जघान् रावणादेश किं वक्ष्येऽहमतः परम् कवचस्यास्य सुभगे कथितो यं मुनिः शिवः त्रिष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः रमा बीजं पराशक्तिस्तारं कीलकमीश्वरी भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः ॐ अस्य श्री लक्ष्मीनारायणकवचस्य शिवऋषिः त्रिष्टुप्छन्दः श्रीलक्ष्मीनारायणदेवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः पूर्णेन्दुवदनं पीतावसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मी विष्णु समन्ततः हसौ नेत्रेवता लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः नारायणाय बाहुमे पातु लक्ष्मी गदाग्रजः नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः आं आं इं इं पादुवक्षो ॐ लक्ष्मी त्रिपुरेश्वरः ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः ह्रीं ह्रीं ऐं ऐं पातु पृष्ठां हसौ लक्ष्मी नृसिंहकः ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः कां खां गां घां गुदं पातु श्रीं लक्ष्मी कैटभान्तकः चां चां जां झां पातु शिष्णां लक्ष्मी लक्ष्मीश्वरः प्रभुः टां ठां डां ढां कटिं पातु नारायणाय नायकः तां थां दां धां पातु चोरु नमो लक्ष्मी जगत्पतिः पां फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः यं ब्रां ब्लां वां पातु जङ्घे हसौ लक्ष्मी गदाधरः शं शं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत्
लंक्षः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात् ङं मं मे पातु लक्ष्मी सह सकलं वपुः इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु यमो मां दक्षिणे पातु नैऋत्यां निर्तिश्यवां वरुणः पश्चिमे व्यान्मां वायव्येवतु मामरुत् उत्तरे धनदः पायात् ईशान्यामी शरोवतु वज्रशक्ति दण्डखड्गा पाशयष्टि ध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीशा परमार्थदा अनन्तः पात्वद्धो नित्यमूर्धे ब्रह्मावतास्य माम् दश दिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः दामोदरोऽवतात् सायं निषादो नरसिंहकः संकर्षणो अर्धरात्रे व्यात् प्रभाते व्यात् त्रिविक्रमः अनिरुद्धः सर्वकालं विश्वक्षेणस्य सर्वतः रणे राजकुले द्यूते विवादे शत्रुसंकटे ॐ ह्रीं ह्रसौं ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु ॐ रणराजचौरिरिपुतः पायास्य मां केशवः ह्रीं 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 हः हसौ हस हसौ वह्निर्वतान् माधवः ह्रीं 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 जलपर्वताग्निभयतः पायात्नन्तो विभुः श्रीं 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 सससाललं प्रतिदिनं लक्ष्मीधवः पातु माम् इतीदं कवचं दिव्यं वज्रपञ्जरकाविधं लक्ष्मीनारायणश्रेष्ठं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मी संवननं तत्त्वं परमार्थरसायनं मंत्रगर्भं जगत्सारं रहस्यं त्रिदिवौकशां दशवारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्येत् लक्ष्मीनारायणं सुधिः त्रिसन्ध्यं यः पठे नित्यं कवचन्मन्मुखोद्दितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचेनपदस्तोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेत् मोक्षं ससाधकः गन्धाष्टकेन विलिखिद्रौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट सौवर्णेनाथ वेष्टयेत् धारयेद् गुटिकां मूर्धने लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्याशु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सा बन्धीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः गुरुपदेशतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्षपुरश्चर्या फलमवाप्नोति साधकः बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन नः सिद्धिः स्यान्मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचेनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं सुयोनिवत् अधुना देवी वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवः प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मा लोकपितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः
वायुश्च बलवान् लोके वरुणो यादसां पतिः कुबेरो विधनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरस्यति दानवान् जघान रावणादेश किं वक्ष्येऽहमतः परम् कवचस्यास्य सुभगे कथितो यं मुनिः शिवः त्रिष्टुप्छन्दो देवता च लक्ष्मी नारायणो मतः रमा बीजं पराशक्तिस्तारं कीलकमीश्वरे भोगापवर्ग सिद्ध्यर्थं विनियोग इति स्मृतः। ओम अस्य श्री लक्ष्मी नारायण कवचस्य शिव ऋषिः त्रिष्टुप छन्दः श्री लक्ष्मी नारायण देवता श्रीं बीजं ह्रीं शक्तिः ओम कीलकं भोगापवर्ग सिद्ध्यर्थे पाठे विनियोगः पूर्णेन्दुवदनं पीतावसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहां ह्रीं ललाटं सदा पातु लक्ष्मी विष्णु समन्ततः हसौ नेत्रेवता लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मी कंठं सदा पातु देवो लक्ष्मी जनार्दनः नारायणाय बाहुमे पातु लक्ष्मी गदाग्रजः नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः आं आं इं इं पादुवक्षो ओम लक्ष्मी त्रिपुरेश्वरः ओम ओम ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः ह्रीं ह्रीं ऐं ऐं पातु पृष्ठां हसौ लक्ष्मी नृसिंहकः ओम औं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः कां खां गां घां गुदं पातु श्रीं लक्ष्मी कैटभान्तकः चां चां झां झां पातु शिष्णां लक्ष्मी लक्ष्मीश्वरः प्रभुः टां ठां डां ढां कटिं पातु नारायणाय नायकः तां थां दां धां पातु चोरु नमो लक्ष्मी जगत्पतिः पां फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः यं ब्रां ब्लां वां पातु जंघे हसौ लक्ष्मी गदाधरः शं शं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत् लंक्षः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात् ङं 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 नं मं मे पातु लक्ष्मी सह सकलं वपुः इन्द्रो मां पूर्वतः पातु वह्निर्वह्नो सदावतु यमो मां दक्षिणे पातु नैऋत्यां निर्तिश्यवां वरुणः पश्चिमे व्यान्मां वायव्येवतु मामरुत् उत्तरे धनदः पायात् ईशान्यामीशरोवतु वज्रशक्ति दण्डखड्गा पाशयष्टि ध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीशा परमार्थदा अनन्तः पात्वद्धो नित्यमूर्धे ब्रह्मावतास्य मां दश दिक्षु सदा पातु लक्ष्मी नारायणः प्रभुः प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः दामोदरो वतात्सायं निषादो नरसिंहका संकर्षणो अर्धरात्रे व्यात् प्रभाते व्यात् त्रिविक्रमः अनिरुद्धः सर्वकालं विश्वक्षेणस्य सर्वतः रणे राजकुले द्यूते विवादे शत्रुसंकटे ओम ह्रीं ह्रसौ ह्रीं श्रीं मूलं लक्ष्मी नारायणो वतु ओम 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 रणराजचौरिरिपुतः पायास्य मां केशवः ह्रीं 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 हः हसौ हस हसौ वह्निर्वतान् माधवः ह्रीं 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 जलपर्वताग्निभयतः पायात्नन्तो विभुः श्रीं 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 सशसाललं प्रतिदिनं लक्ष्मीधवः पातु माम्
इतीदं कवचं दिव्यं वज्रपञ्जरकाविधम् लक्ष्मीनारायणश्रेष्ठं चतुर्वर्गफलप्रदम् सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदम् लक्ष्मी संवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकशां दशवारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्येत् लक्ष्मीनारायणं सुधिः त्रिसन्ध्यं यः पठे नित्यं कवचन्मन्मुखोद्दितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचीनपदस्तोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेत् मोक्षं ससाधकः गन्धाष्टकेन विलिखिद्रौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट सौवर्णेनाथ वेष्टयेत् धारयेद् गुटिकां मूर्धने लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्याशु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सा बन्धीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः गुरुपदे सतो धृत्वा गुरुं ध्यात्वा मनुञ्जपन् वर्णलक्षपुरश्चर्या फलमवाप्नोति साधकः बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन नः सिद्धिः स्यान्मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वात्तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमम् गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं सुयोनिवत् अधुना देवी वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवः प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मा लोकपितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः वायुश्चबलवान् लोके वरुणो यादसां पतिः कुबेरो विधनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरस्यति दानवान् जघान् रावणादेश किं वक्ष्येऽहमतः परम् कवचस्यास्य सुभगे कथितो यं मुनिः शिवः त्रिष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः रमा बीजं पराशक्तिस्तारं कीलकमेश्वरी भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः ॐ अस्य श्री लक्ष्मीनारायणकवचस्य शिवऋषिः त्रिष्टुप्छन्दः श्रीलक्ष्मीनारायणदेवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः पूर्णेन्दुवदनं पीतावसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहां ह्रीं ललाटं सदा पातु लक्ष्मी विष्णु समन्ततः हसो नेत्रेवता लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः नारायणाय बाहुमे पातु लक्ष्मी गदाग्रजः
नमः पार्श्वौ सदा पातु लक्ष्मीनन्दैकनन्दनः। आं आं इं इं पादुवक्षो ॐ लक्ष्मी त्रिपुरेश्वरः। ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः। ह्रीं ह्रीं ऐं ऐं पातु पृष्ठां हसौ लक्ष्मी नृसिंहकः। ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः। कां खां गां घां गुदां पातु श्रीं लक्ष्मी कैटभान्तकः। चां चां जां झां पातु शिष्णां लक्ष्मी लक्ष्मीश्वरः प्रभुः। टां ठां डां ढां कटिं पातु नारायणाय नायकः। तां तां दां धां पातु चोरु नमो लक्ष्मी जगत्पतिः। पां फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं ब्रां ब्लां वां पातु जङ्घे हसौ लक्ष्मी गदाधरः। शं शं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत्। लङ्क्षः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात्। ङ्लं ञं ङ्लं नं मं मे पातु लक्ष्मी सह सकलं वपुः। इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु। यमो मां दक्षिणे पातु नैऋत्यां निर्तिश्यवां। वरुणो पश्चिमे व्यान्मां वायव्येवतु मामरुत्। उत्तरे धनदः पायात् ईशान्यामीशरोवतु। वज्रशक्ति दण्डखड्गा पाशयष्टि ध्वजाङ्किताः। सशूलाः सर्वदा पान्तु दिगेशा परमार्थदा। अनन्तः पात्वद्धो नित्यमूर्धे ब्रह्मावतास्य माम्। दश दिक्षु सदा पातु लक्ष्मी नारायणः प्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरो वतात् सायं निषादो नरसिंहकः। संकर्षणो अर्धरात्रे व्यात् प्रभाते व्यात् त्रिविक्रमः। अनिरुद्धः सर्वकालं विश्वक्षेणस्य सर्वतः। रणे राजकुले द्यूते विवादे शत्रुसङ्कटे। ॐ ह्रीं ह्रसौ ह्रीं श्रीं मूलं लक्ष्मी नारायणो वतु। ॐ ॐ ॐ रणराजचौरिरिपुतः पायास्य मां केशवः। ह्रीं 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 हः हः हसौ हस हसौ वह्निर्वतानमाधवः। ह्रीं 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 जलपर्वताग्निभयतः पायात्नन्तो विभुः। श्रीं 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 सससाललं प्रतिदिनं लक्ष्मीधवः पातु माम्। इतीदं कवचं दिव्यं वज्रपञ्जरकाविधं। लक्ष्मीनारायणश्रेष्ठं चतुर्वर्गफलप्रदं। सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं। लक्ष्मी संवननं तत्त्वं परमार्थरसायनं। मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकशां। दशवारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः। स्वप्ने वरप्रदं पश्येत् लक्ष्मी नारायणं सुधिः। त्रिसन्ध्यं यः पठे नित्यं कवचन्मन्मुखोद्दितं। स याति परमं धाम वैष्णवं वैष्णवेश्वरः। महाचेनपदस्तोपे यः पठेदात्मचिन्तकः। आनन्दपूरितस्तूर्णं लभेत् मोक्षं ससाधकः। गन्धाष्टकेन विलिख्येद्रौ भूर्जे जपन्मनुं। पीतसूत्रेण संवेष्ट सौवर्णेनाथ वेष्टयेत्। धारयेद् गुटिकां मूर्धने लक्ष्मी नारायणं स्मरन्। रणे रिपुन् विजित्याशु कल्याणी गृहमाविशेत्। वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना। सा बन्धीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः। गुरुपदेशतो धृत्वा गुरुं ध्यात्वा मनुञ्जपन्। वर्णलक्षपुरश्चर्या फलमवाप्नोति साधकः। बहुनोक्तेन किं देवी कवचस्यास्य पार्वती। विनानेन नः सिद्धिः स्यान्मन्त्रस्यास्य महेश्वरी। सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात्परम्।
अभक्ताय न दातव्यं कुचलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीन पदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मी नारायण प्रियं वज्रपञ्जरकं वर्म गोपनीयं सुयोनिवत् अधुना देवी वक्ष्यामि लक्ष्मी नारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवः प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मा लोकपितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः वायुश्च बलवान् लोके वरुणो यादसां पतिः कुबेरो विधनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरस्यति दानवान् जघान् रावणादेश्य किं वक्ष्येऽहमतः परम् कवचस्यास्य सुभगे कथितो यं मुनिः शिवः त्रिष्टुप्छन्दो देवता च लक्ष्मी नारायणो मतः रमा बीजं पराशक्तिस्तारं कीलकमेश्वरे भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः ॐ अस्य श्री लक्ष्मी नारायण कवचस्य शिवऋषिः त्रिष्टुप्छन्दः श्रीलक्ष्मी नारायण देवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः पूर्णेन्दुवदनं पीतावसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहां ह्रीं ललाटं सदा पातु लक्ष्मी विष्णु समन्ततः हसौ नेत्रेवता लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मी कंठं सदा पातु देवो लक्ष्मी जनार्दनः नारायणाय बाहुमे पातु लक्ष्मी गदाग्रजः नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः आं आं इं इं पादुवक्षो ॐ लक्ष्मी त्रिपुरेश्वरः ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः ह्रीं ह्रीं ऐं ऐं पातु पृष्ठां हसौ लक्ष्मी नृसिंहकः ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः चं छं झं झं पातु शिष्णं लक्ष्मी लक्ष्मीश्वरः प्रभुः टं ठं डं ढं कटिं पातु नारायणाय नायकः तां थां दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः पां फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः यं ब्रं ब्लं वं पातु जङ्घे हसौ लक्ष्मी गदाधरः शं शं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत् लङ्क्षः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात् ङं ञं ङं नं मं मे पातु लक्ष्मी सह सकलं वपुः इन्द्रो मां पूर्वतः पातु वह्निर्वह्नो सदावतु यमो मां दक्षिणे पातु नैऋत्यां निर्तिष्यवां वरुणो पश्चिमे व्यान्मां वायव्येवतु मामरुत् उत्तरे धनदः पायात् ईशान्यामीशरोवतु वज्रशक्ति दण्डखड्गा पाशयष्टि ध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीशा परमार्थदा
अनन्तः पात्वद्धो नित्यमूर्धे ब्रह्मावतास्य माम्। दश दिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरोऽवतात् सायं निषादो नरसिंहकः। संकर्षणो अर्धरात्रे व्यात् प्रभाते व्यात् त्रिविक्रमः। अनिरुद्धः सर्वकालं विश्वक्षेणस्य सर्वतः। रणे राजकुले द्यूते विवादे शत्रुसंकटे। ॐ ह्रीं ह्रसौ ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु। ॐ ॐ ॐ रणराजचौरिरिपुतः पायास्य मां केशवः। ह्रीं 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 हः हः हसौ हस हसौ वहनेर्वतान् माधवः। ह्रीं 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 जलपर्वताग्निभयतः पायात्नन्तो विभुः। श्रीं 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 सससाललं प्रतिदिनं लक्ष्मीधवः पातु माम्। इतीदं कवचं दिव्यं वज्रपञ्जरकाविधं लक्ष्मीनारायणश्रेष्ठं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मी संवननं तत्त्वं परमार्थरसायनं मंत्रगर्भं जगत्सारं रहस्यं त्रिदिवोकशां। दशवारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः। स्वप्ने वरप्रदं पश्येत् लक्ष्मीनारायणं सुधिः। त्रिसन्ध्यं यः पठे नित्यं कवचन्मन्मुखोद्दितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः। महाचेनपदस्तोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेत् मोक्षं ससाधकः। गन्धाष्टकेन विलिखिद्रौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट सौवर्णेनाथ वेष्टयेत्। धारयेद् गुटिकां मूर्धने लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्याशु कल्याणी गृहमाविशेत्। वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सा बन्धीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः। गुरुपदेशतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्षपुरश्चर्या फलमवाप्नोति साधकः। बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन नः सिद्धिः स्यान्मन्त्रस्यास्य महेश्वरी। सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचेनपदस्थाय दातव्यं कवचोत्तमम् गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं सुयोनिवत्। अधुना देवी वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया। श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवः प्रसीदति परः पुमान्। यस्य धारणमात्रेण ब्रह्मा लोकपितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः। सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः वायुश्च बलवान् लोके वरुणो यादसां पतिः। कुबेरो विधनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरस्यति दानवान्। जघान् रावणादेश्य किं वक्ष्येऽहमतः परम् कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः। त्रिष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः रमा बीजं पराशक्तिस्तारं कीलकमीश्वरी
भोगापवर्ग सिद्ध्यर्थं विनियोग इति स्मृतः। ओम अस्य श्री लक्ष्मी नारायण कवचस्य शिव ऋषिः त्रिष्टुप् छन्दः श्री लक्ष्मी नारायण देवता श्रीं बीजां ह्रीं शक्तिः ओम कीलकां भोगापवर्ग सिद्ध्यर्थे पाठे विनियोगः। पूर्णेन्दुवदनं पीतावसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मी नारायणं भजे। ओम वासुदेवोऽवतु मे मस्तकं सशिरोरुहां ह्रीं ललाटं सदा पातु लक्ष्मी विष्णु समन्ततः। हसौ नेत्रे वता लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः। श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः। लक्ष्मी कंठं सदा पातु देवो लक्ष्मी जनार्दनः। नारायणाय बाहुमे पातु लक्ष्मी गदाग्रजः। नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः। आं आं इं इं पादुवक्षो ओम लक्ष्मी त्रिपुरेश्वरः। ओम ओम ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः। ल्रीं ल्रीं ऐं ऐं पातु पृष्ठां हसौ लक्ष्मी नृसिंहकः। ओम औं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः। कां खां गां घां गुदं पातु श्रीं लक्ष्मी कैटभान्तकः। चां चां जां झां पातु शिश्नां लक्ष्मी लक्ष्मीश्वरः प्रभुः। टां ठां डां ढां कटिं पातु नारायणाय नायकः। तां तां दां धां पातु चोरु नमो लक्ष्मी जगत्पतिः। पां फं बं भं पातु जानु ओम ह्रीं लक्ष्मी चतुर्भुजः। यं ब्रां ब्लां वां पातु जङ्घे हसौ लक्ष्मी गदाधरः। शं शं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत्। लङ्क्षः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात्। ङ्लं ञं ङ्लं नं मं मे पातु लक्ष्मी सह सकलं वपुः। इन्द्रो मां पूर्वतः पातु वह्निर्वह्नो सदावतु। यमो मां दक्षिणे पातु नैऋत्यां निर्दिश्य मां। वरुणः पश्चिमे व्यान्मां वायव्येवतु मामरुत्। उत्तरे धनदः पायात् ईशान्यामी शरोवतु। वज्रशक्ति दंड खड्गा पाशयष्टि ध्वजाङ्किताः। सशूलाः सर्वदा पान्तु दिगीशा परमार्थदा। अनन्तः पात्वद्धो नित्यमूर्धे ब्रह्मावतास्य मां। दश दिक्षु सदा पातु लक्ष्मी नारायणः प्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरो वतात्सायं निषादो नरसिंहका। संकर्षणो अर्धरात्रे व्यात् प्रभाते व्यात् त्रिविक्रमः। अनिरुद्धः सर्वकालं विश्वक्षेणस्य सर्वतः। रणे राजकुले द्यूते विवादे शत्रुसंकटे। ओम ह्रीं ह्रसौ ह्रीं श्रीं मूलं लक्ष्मी नारायणोऽवतु। ओम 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 रणराजचौरिरिपुतः पायास्य मां केशवः। ह्रीं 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 हः हसौ हस हसौ वह्निर्वतान् माधवः। ह्रीं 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 जलपर्वताग्निभयतः पायात्नन्तो विभुः। श्रीं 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 सससाललं प्रतिदिनं लक्ष्मीधवः पातु माम्। इतीदं कवचं दिव्यं वज्रपञ्जरकाविधं। लक्ष्मीनारायणश्रेष्ठं चतुर्वर्गफलप्रदं। सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं। लक्ष्मी संवननं तत्त्वं परमार्थरसायनं। मंत्रगर्भं जगत्सारं रहस्यं त्रिदिवोकशां। दशवारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः। स्वप्ने वरप्रदं पश्येत् लक्ष्मी नारायणं सुधिः।
त्रिसन्ध्यं यः पठे नित्यं कवचन्मन्मुखोद्दिताम् स याति परमं धाम वैष्णवं वैष्णवेश्वरः। महाचीनपदस्तोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेत् मोक्षं ससाधकः। गन्धाष्टकेन विलिखिद्रौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट सवर्णेनाथ वेष्टयेत्। धारयेद् गुटिकां मूर्धने लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्याशु कल्याणी गृहमाविशेत्। वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सा बन्धीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः। गुरुपदेशतो धृत्वा गुरुं ध्यात्वा मनुञ्जपन् वर्णलक्षपुरश्चर्या फलमवाप्नोति साधकः। बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन नः सिद्धिः स्यान्मन्त्रस्यास्य महेश्वरी। सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं सुयोनिवत्। अधुना देवी वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया। श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवः प्रसीदति परः पुमान्। यस्य धारणमात्रेण ब्रह्मा लोकपितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः वायुश्च बलवान् लोके वरुणो यादसां पतिः कुबेरो विधनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरस्यति दानवान् जघान् रावणादेश किं वक्ष्येऽहमतः परम् कवचस्यास्य सुभगे कथितो यं मुनिः शिवः त्रिष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः रमा बीजं पराशक्तिस्तारं कीलकमीश्वरी भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। ॐ अस्य श्री लक्ष्मीनारायणकवचस्य शिवऋषिः त्रिष्टुप्छन्दः श्रीलक्ष्मीनारायणदेवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। पूर्णेन्दुवदनं पीतावसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मी विष्णु समन्ततः हसो नेत्रेवता लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः नारायणाय बाहुमे पातु लक्ष्मी गदाग्रजः नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः आं आं इं इं पादुवक्षो ॐ लक्ष्मी त्रिपुरेश्वरः ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः ह्रीं ह्रीं ऐं ऐं पातु पृष्ठां हसो लक्ष्मी नृसिंहकः ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः कां खां गां घां गुदां पातु श्रीं लक्ष्मी कैटभान्तकः
चां चां जां झां पातु शिष्णां लक्ष्मी लक्ष्मीश्वरः प्रभुः। टां ठां डां ढां कटिं पातु नारायणाय नायकः। तां तां दां धां पातु चोरु नमो लक्ष्मी जगत्पतिः। पां फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं ब्रां ब्लां वां पातु जङ्घे हसौ लक्ष्मी गदाधरः। शं शं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत्। लङ्क्षः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात्। ङं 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 मं मे पातु लक्ष्मी सह सकलं वपुः। इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु। यमो मां दक्षिणे पातु नैऋत्यां निर्तिश्यवां। वरुणः पश्चिमे व्यान्मां वायव्येवतु मामरुत्। उत्तरे धनदः पायात् ईशान्यामी शरोवतु। वज्रशक्ति दण्ड खड्गा पाशयष्टि ध्वजाङ्किताः। सशूलाः सर्वदा पान्तु दिगीशा परमार्थदा। अनन्तः पात्वद्धो नित्यमूर्धे ब्रह्मावतास्य मां। दश दिक्षु सदा पातु लक्ष्मी नारायणः प्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरोऽवतात् सायं निषादो नरसिंहकः। संकर्षणो अर्धरात्रे व्यात् प्रभाते व्यात् त्रिविक्रमः। अनिरुद्धः सर्वकालं विश्वक्षेणस्य सर्वतः। रणे राजकुले द्यूते विवादे शत्रुसङ्कटे। ॐ ह्रीं ह्रसौ ह्रीं श्रीं मूलं लक्ष्मी नारायणो वतु। ॐ ॐ ॐ रणराजचौरिरिपुतः पायास्य मां केशवः। ह्रीं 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 हः हः हसौ हस हसौ वह्निर्वतान् माधवः। ह्रीं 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 जलपर्वताग्निभयतः पायात्नन्तो विभुः। श्रीं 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 सससाललं प्रतिदिनं लक्ष्मीधवः पातु माम्। इतीदं कवचं दिव्यं वज्रपञ्जरकाविधं। लक्ष्मीनारायणश्रेष्ठं चतुर्वर्गफलप्रदं। सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं। लक्ष्मी संवननं तत्त्वं परमार्थरसायनं। मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकशां। दशवारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः। स्वप्ने वरप्रदं पश्येत् लक्ष्मी नारायणं सुधिः। त्रिसन्ध्यं यः पठे नित्यं कवचन्मन्मुखोद्दितं। स याति परमं धाम वैष्णवं वैष्णवेश्वरः। महाचेनपदस्तोऽपि यः पठेदात्मचिन्तकः। आनन्दपूरितस्तूर्णं लभेत् मोक्षं ससाधकः। गन्धाष्टकेन विलिख्येद्रौ भूर्जे जपन्मनुं। पीतसूत्रेण संवेष्ट सौवर्णेनाथ वेष्टयेत्। धारयेद् गुटिकां मूर्धने लक्ष्मी नारायणं स्मरन्। रणे रिपुन् विजित्याशु कल्याणी गृहमाविशेत्। वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना। सा बन्धीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः। गुरुपदेशतो धृत्वा गुरुं ध्यात्वा मनुञ्जपन्। वर्णलक्षपुरश्चर्या फलमवाप्नोति साधकः। बहुनोक्तेन किं देवी कवचस्यास्य पार्वती। विनानेन नः सिद्धिः स्यान्मन्त्रस्यास्य महेश्वरी। सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात्परम्। अभक्ताय न दातव्यं कुचलाय दुरात्मने। दीक्षिताय कुलीनाय स्वशिष्याय महात्मने। महाचेनपदस्थाय दातव्यं कवचोत्तमम्। गुह्यं गोप्यं महादेवी लक्ष्मी नारायण प्रियं। वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत्।